अतुलित बलधामन् हेमशैलाभदेहं दनुजवनकृशानं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। अयि मान्याः, श्री वेंकटेश्वर वेद विश्वविद्यालयस्य सम्माननीयाः कुलपतयः आचार्याः राणी सदाशिवमूर्ति महाशयाः, अत्र समुपस्थिताः गुरुकुल कांगड़ी विश्वविद्यालयस्य सम्मान्याः कुलपतयः शतांशु महाशयाः, एतस्य विश्वविद्यालयस्य सम्मान्याः आचार्याः वेदपाठिनः, अत्र उपस्थिताः भ्रातरः श्रीमन्तः आचार्याः रामसुब्रह्मण्यं महाशयाः, सुदूरात् समायाताः न्योपाने बन्धवः, अत्र अधिमञ्चं वक्तृत्वेन उपस्थिताः प्रेमराज न्योपाने महाशयाः, अत्र आध्यक्ष्यं निर्वोढव्यम् इति कारणेन अहम् उपस्थितः। किन्तु विषयः तादृशः अस्ति यत्र किञ्चित् वक्तव्यमेव अस्ति। कदाचित् छात्राः ये वेदबटवः सन्ति तेषु कदाचित् एतादृशी जिज्ञासा भवति, अस्माभिः इदानीं तु मुद्रितं पुस्तकं तु पठ्यते, किन्तु प्राचीनः इतिहासः एतस्य कीदृशः, कदाचित् तेषां मनसि जिज्ञासा भवति। ये इदानीं 50 वर्षीयाः भवन्ति तेषामपि मनसि इदानीं जिज्ञासा भवति। यदि केचन तादृशाः पंडिताः वेदपारायणावसरे अपि इदानीम् आधुनिकम् ऐप् उपयुज्यैव पारायणं कुर्वते, एवं तादृशाः सन्ति। ततोपि पृष्ठतः गच्छामः यदि, तर्हि ते पुस्तकानि दृष्ट्वा कदाचित् केचन तादृशाः स्युः कुत्रचित् प्रदेशे। ततः पूर्वं गच्छामः, केवलं स्मृतिः एव तेषां किम् इदानीं पाम् टाप् भवति, केवलं स्मृतिः एव भवति। स्मृतिमाश्रित्यैव तेषां वेदपारायणं भवति इति एकत्र। इदानीं ये 50 वयस्काः सन्ति ते इदं सर्वं दृष्टवन्तः, इदं त्रैविध्यमपि दृष्टवन्तः। किन्तु ये छात्राः सन्ति तैः छात्रैः केवलं मुद्रितं पुस्तकं दृष्टमस्ति, मोबाइल PDF दृष्टमस्ति। तादृशाः साक्षात् वेदमूर्तयः ये स्मृतिं सन्धाय वेदपारायणं कुर्वते तेपि केचन दृष्टाः तैः। क्षेत्रस्थैः इदं सर्वत्र अवलोक्यते, क्षेत्रस्थैः अवलोक्यते। ततः पूर्वतनः कश्चन इतिहासः अस्ति। मुद्रितानां सर्वेषां ग्रन्थानाम् एतादृशः कश्चन इतिहासः अस्ति। तादृशः कश्चन कालः तालपत्रे ग्रन्थानां लेखनं, भूर्जपत्रे लेखनम्, एवं कालः अस्ति इति छात्राः शृण्वन्ति। येषां भाग्यं फलितमस्ति ते छात्राः ग्रन्थालयान् गत्वा ते अवलोकयन्ति। पुस्तकानाम् एतादृशी अपि काचन गतिः आसीदिति ते अवलोकयन्ति। तत्र दर्शयन्ति, पश्यतु एषा पाण्डुलिपिः अस्ति, अत्र संरक्षिता अस्ति, एतावत् पर्यन्तमेव भवति। किन्तु तत्र कथं वा पाठः आसीत्, तत्र कथं वा लेखनम् आसीत्, कदाचित् भाग्येनैव एतस्य दर्शनं भवति। कदाचित् छात्राः अस्मिन् विषये अस्माभिः असकृत् बोधनीयाः अपि भवन्ति। तत्र का लेखनशैली, इदानीं यथा मुद्रणमस्ति, मुद्रणं तु केवलं मेकानिकल भवति, किन्तु तस्मिन् समये तादृशं लेखनमस्ति। एकवारं स्टाइलस् या लेखनी इति उच्यते,
लेखनी संस्थाप्यते यावत् पंक्ति परिसमाप्ति तस्य उत्थानमेव नासीत् तथा अक्षराणि लिख्यन्ते स्म। यदि 100 अक्षराणि तर्हि यावत् पंक्ति तावत् पर्यन्तं स्टाइलस् इत्यस्य लेखन्याः उत्थानमेव न भवति स्म। अनन्तरं प्रतिपंक्ति यदि गणनां कुर्मः, यदि मितिः यदि गण्यते तर्हि प्रतिपंक्ति तावानेव तत्र मध्ये छेदः भवति आन्तं यावत्। यदि 1 cm इति अथवा 1 mm इति त्यक्तमस्ति मध्ये पंक्ति मध्ये, तर्हि आन्तं यावत् 1 mm एव भवति, कुत्रापि व्यत्यासः न भवति। यदि प्रतिपत्रं यदि 6 पंक्तयः सन्ति, 6 पंक्तयः अवश्यमेव भवन्ति। प्रायशः अक्षर संख्या अपि तथैव भवति। यदि प्रतिपंक्तौ 100 अक्षराणि तर्हि एवं 6 पंक्तिषु तावन्त्येव 100 अक्षराणि। एतावत् सुनिश्चितता तेषां लेखन शैल्यां, प्राचीनानां लेखन शैल्याम् आसीत्। इदानीं यदि सामान्यं कमपि बालकं वयम् एतत् दद्मः पत्रमत्र लिखतु इति एतावत् प्रशिक्षणं दीयते, तदानीमपि तथा लेखनं सुलभं नासीत्। तदपि कस्मिंश्चित् पत्रे तादृशं पत्रम् अतीव किं जठरं भवति। जठरमिति कथम् उच्यते? अतीव रूक्ष्णं भवति। रूक्ष्णं पत्रं तस्य मृद्वीकरणं क्रियते स्म केनचित् प्रयोगेण। मृद्वीकरणेन लेखनशक्तिः तत्र योज्यते, लेखन्या तत्र संस्कारः भवति, लेखनसंस्कारः क्रियते, ततः परं लेखनं भवति स्म। एतदपि कदाचित् छात्राः अस्माभिः बोधनीयाः भवन्ति। अत एव तत्र मैनुस्क्रिप्ट हेरिटेज इति पदं प्रयुक्तम् अस्माकं शीर्षके नेपाल देशीय मातृका संपदां परिरक्षणम् इति विषय। भारत नेपाल देशयोः मातृका परिरक्षण विषये, संपदां विषये चिन्तनं तु बहु भवेत्। तद् विषयद्वयम् अतीव प्रसारे अस्ति। तद् आचार्यैः ज्ञायते, सर्वैरपि ज्ञायते। काष्ठमण्डपे त्रिभुवन विश्वविद्यालयस्य यत्र मातृकागारः अस्ति, रामायणस्य या मातृका अस्ति दशमशताब्दस्य, सा मातृका एव एतावत् पर्यन्तं प्राचीनतमा इति गण्यते। 1052 इति तस्य कालनिर्णयः कृतः अस्ति। एवमेव महाभारतस्यापि स एव, अर्थात् तस्याः तत्र या मातृका अस्ति तां मातृकाम् आश्रित्य यैः पाठसम्पादनं विहितमस्ति तैः इदमुच्यते उपलब्धमातृकासु तत्र बहूनि विशेषणानि सन्ति। उपलब्धासु सम्पूर्णमातृकासु, एकलिपिलिखितासु मातृकासु, समानाक्षरलिखितासु मातृकासु, मध्ये अन्यहस्तसंयोगः नास्ति तादृश्यः मातृकाः इति बहूनि विशेषणानि सन्ति। आन्तं यावत् कदाचित् एकेनैव सा मातृका लिखिता, एवम् एतानि विशेषणानि सन्ति। तादृशी सा एका एव मातृका अस्ति प्रपञ्चे। आन्तं यावत् एकेन लिखितं, तदपि एकरूपमस्ति अक्षरम्, अन्यहस्तस्पर्शः नास्ति, एतावत्। अतः सम्पादने तस्याः मातृकायाः अत्यन्तं प्रामाण्यम् अङ्गीकृतमस्ति बहुत्र। मातृका शकलानि तु बहूनि सन्ति। कदाचित् स्वर्गारोहण पर्वणः एकैव मातृका उपयुक्ता, अन्येषां पर्वणामेव मध्ये मध्ये अन्यमातृकाणामपि उपयोगः कृतः अस्ति। तत्र कारणमस्ति। नेपालदेशे तत्र स्थितस्य मातृकाग्रन्थस्य विषये, तस्य स्वीकारविषये किञ्चित् विशिष्टं कारणमस्ति। या मातृका असकृत् उपयुज्यते तत्र हानिः सम्भाव्यते। ग्रन्थालयात् अहं यदि एकं पुस्तकम् अथवा एकां मातृकां बहिः आनयामि, असकृत् पठामि, कदाचित् आदौ मध्ये अन्ते अथवा यत्र यत्र उपयोगः अधिकः भवति तत्र कदाचित् भञ्जनं सम्भाव्यते, कदाचित् पत्राणां लोपः सम्भाव्यते, अक्षराणां विच्छेदः सम्भाव्यते। किन्तु सा मातृका तादृशी मातृका अस्ति यस्याः मातृकायाः तदानीन्तने काले
प्रामाण्यम् अङ्गीकृतम्, अतः तत् आधाररूपेण संस्थापितम् आसीत् इति कुत्रचित् उल्लेखः अपि अस्ति। ततः परम् आचार्यैः उल्लेखः कृतः रञ्जनलिपिविषये। काश्यां त्रिपाठिमहाशयाः नाट्यशास्त्रस्य सम्पादनं कुर्वन्ति स्म। इदानीं तत् कार्यं तु पूर्णं जातमस्ति। नाट्यशास्त्रस्य अत्यन्तं प्रामाणिकी मातृका नेपालदेशे रञ्जनलिप्याम् लिखिता अस्ति इति एतद् अङ्गीकृतं भवति। रञ्जनलिप्यां रञ्जन नेपालदेशीया अत्यन्तं मुख्या लिपिः अस्ति। रञ्जनलिप्यां लिखिता अभिनव भारती सहिता काचित् मातृका त्रिभुवन ग्रन्थालये अस्ति। सा मातृका त्रिपाठिवर्यैः वाराणस्यां उपयुक्ता IGNCA इति संस्थातः तस्य प्रकाशनमपि जातमस्ति। अहम् एतत् किमर्थं कथयामि, तत्र कारणानि सन्ति बहूनि। 1937 इति वर्षे बरोडा रिसर्च इंस्टीट्यूट बरोडा, महाराजा सयाजीराव MS यूनिवर्सिटी बरोडा, ततः अभिनव भारती सहितं नाट्यशास्त्रं, तत्र तस्य संशोधनं प्रारब्धं। का मातृका आसीत्? देवनागरी लिपिता मातृका न, मलयाललिप्यां लिखिता मातृका बरोडा प्रान्ते संशोधनाय स्वीकृता। मातृका संचारस्य इतिहासं पश्यन्तु। तत्र आधारभूता मातृका अस्ति मलयाललिपि लिखिता मातृका। अभिनव भारती अपि मलयाललिप्यामेव लिखिता। सम्पादकः के कृष्णमूर्ति, अनन्तरम् अन्ये दाक्षिणात्याः पंडिताः। तत्र कारणमस्ति, बहु कालात् पूर्वं सा मातृका केरलदेशतः मलयाल तत्र बरोडा प्रान्तं प्रति सा मातृका नीता केनचित् अत एव उच्यते तत्र मराठा राजाः ते अत्र दक्षिणदेशम् आगताः। तदानीं तैः एषा मातृका लब्धा, ते तां मातृकां नीतवन्तः बरोडा प्रान्ते। तत्र तथैव सा मातृका रक्षिता। पश्यन्तु, सा एकैव संपूर्णा मातृका अस्ति अभिनव भारत्याः। अन्या कापि तादृशी मातृका प्रपञ्चे नास्ति। अर्थात् मातृका संचारः ईदृशः अस्ति। तत्र नेपालदेशे मातृका भञ्जकानां मातृका दाहिनां संचारः तत्र न जातः। तत्र कारणमिदमस्ति, बहवः ये मातृका भञ्जकाः आसन् ते तत्र न गतवन्तः। अतः तत्र बह्व्यः मातृकाः, विशेषतः तन्त्रशास्त्र मातृकाः, ईदृश्यः प्राचीन मातृकाः तत्र संरक्षिताः। कदाचित् NGMP प्रोजेक्ट मध्ये सर्वे जानन्ति, डोमिनिक गुडाल इति कश्चित् आसीत्, तत्र ब्रिटिश इंग्लैंड देशीयः। तत्र सः रघुवंशस्य रघुपञ्चिका इति काञ्चित् मातृकां दृष्टवान्। अत्यन्तं पुरातनी मातृका, नवमशताब्दस्य रघुपञ्चिका भवति। रघुपञ्चिका इति टीका अस्ति रघुवंशस्य। सर्वप्रथमा टीका सा एव भवति रघुवंशस्य। ततः प्राचीना कापि टीका नास्ति, रघुपञ्चिका इति। तस्याः पञ्चिकायाः एका एव प्रतिः तत्र नेपाल देशे तेन लब्धा। अर्थात् नेपाल देशीय मातृकाणां रहस्यमस्ति, तद् बहु अस्ति, तत्र गत्वा द्रष्टव्यमस्ति। एतावत् पर्यन्तं एतत् जातमस्ति, भारते NGMP मातृकाणां प्रतिकृतिः नास्ति। नेपाले महाशयाः भवन्तः वक्तुं शक्नुवन्ति, भारतदेशे NGMP मातृकाणां अत्र प्रतिकृतिः न प्राप्ता अस्ति। कदाचित् स्वकीयेन प्रयत्नेन कश्चित् लब्धवान् स्यात्, किन्तु सर्वासां मातृकाणाम् अत्र संग्रहः एतावता न कृतः अस्ति। किन्तु अन्यत्र यूरोप् मध्ये सर्वत्र प्रसारः जातः अस्ति, तेषां पार्श्वे अस्ति। तत्र ग्रोइञ्जन् विश्वविद्यालये यानि अनुसन्धानानि भवन्ति मातृकाः आश्रित्य, ताः सर्वाः अपि मातृकाः विशेषतः NGMP मातृकाः एव आश्रित्य भवन्ति। कारणमिदं, NGMP प्रोजेक्ट मध्ये याः मातृकाः संगृहीताः, रेरेस्ट ऑफ रेर इति उच्यते अस्माभिः, ताः सर्वाः अपि मातृकाः ततः एव सन्ति। इदं द्वितीयं,
भारत मातृका संपदः इति भारते तादृश्यः अपि मातृकाः सन्ति यासां मातृकाणाम् अर्धं भागः अत्र अस्ति अर्धं भागः अन्यत्र अस्ति न्यायशास्त्रस्य प्राचीनन्याय टीकानां कदाचित् अस्माकम् आचार्यः के गोविंदन महाशयः अत्र अस्माकं नेशनल संस्कृत यूनिवर्सिटी राष्ट्रीय संस्कृत विद्यापीठे आसन् ते कथयन्ति स्म इदं गंगानाथ झा रिसर्च इंस्टिट्यूट प्रयागराजे बह्व्यः तादृश्याः मातृकाः सन्ति यासां मातृकाणाम् अर्धं भागः भारते अस्ति अर्धं भागः लण्डन् मध्ये अस्ति कारणं कश्चित् अत्र पठितवान् तत्र अस्ति हा कारणं किं तत्र कारणमस्ति अर्धं सः पठितवान् अत्र गमनावसरे किं कृतवान् तत्र गत्वा कार्यं करोमि इति नीतवान् पुनः भारतं नैव आगतवान् तैः एवम् उल्लेखः कृतः अस्ति एवमेव कदाचित् मया काचित् मातृका सम्पादिता अहमपि तां मातृकां दृष्टवान् काचित् मातृका अस्ति किरातार्जुनीयस्य काचित् टीका अस्ति एषा टीका मया भण्डारकर ओरिएंटल रिसर्च इंस्टिट्यूट मध्ये लब्धा किन्तु सा मातृका कुत्रापि कैटलॉग मध्ये उल्लिखिता नास्ति कुत्रापि कैटलॉग मध्ये नास्ति एवमेव जिज्ञासया दृष्टवान् अरे काचित् मातृका अस्ति अत्र आदिः नास्ति अन्त्यं नास्ति किमिदम् इति तदानीं मम जिज्ञासा प्रवृत्ता अहं जिज्ञासया तद् दृष्टवान् भट्टमहाशयं गुजरात देशीयं पृष्टवान् एषा काचित् मातृका मया लब्धा किं करोमि इति सः परिशील्य उक्तवान् एषा तु रेरेस्ट् मातृका भवति भो पठतु इति सः उक्तवान् हिण्ट् उक्तवान् एवमेवं करणीयम् ये वैयाकरणाः सन्ति ते जानन्ति किमपि पदमस्ति समस्तं पदं मारुतसखः इति पदमस्ति अग्नेः नाम किन्तु अमरकोशे एतन्नाम नास्ति मारुतसखः इति मारुतसखः अग्निः भवति एतत् कारणमिदं तस्य व्याख्यानं पंचमहाकाव्य व्याख्यानेषु तत्र तत्र अस्ति प्रायशः दशमशतकानन्तरं महाकाव्य व्याख्यानं यद्यद् भवति तत्सर्वं व्याकरणभूयिष्ठं व्याख्यानम् अस्माभिः यद् व्याख्यानं पठ्यते व्याकरणमुखेन साहित्य काव्य व्याख्यानं पठ्यते अस्माभिः प्रश्न प्रतिप्रश्न पूर्वकम् अस्माभिः व्याख्यानं पठ्यते सरसं वाक्यभूयिष्ठं व्याख्यानं न पठ्यते नैव अधीयते तत्र व्याकरणसूत्राणि मध्ये आयान्ति वाक्यसंयोगः क्रियते अनुवादः क्रियते एवं काव्यानि अध्याप्यन्ते अधीयन्ते च प्राचीन व्याख्यानानां दर्शनेन दशमशतकतः पूर्वतन व्याख्यानानां दर्शनेन इदं ज्ञायते प्राचीनकाले काव्याध्यापनम् इदानीं यथा गद्यं भवति खलु तथा एव आसीत् अर्थात् सुलभैः शब्दैः काव्यपदानाम् अनुवादः आसीत् व्याख्याने तादृशम् इदं रघुपञ्चिका व्याख्यानम् अस्ति तत्र व्याकरणं तादृशं बहु नास्ति अन्तिमे वाक्यद्वयं व्याकरणविषयकं भवति सर्वत्र किन्तु ततः पूर्वं सर्वं काव्यविषयकमेव भवति अलङ्कारविषयकं भवति अलङ्कारस्य सङ्गमः कथं करणीयः एवं सर्वं भवति किन्तु व्याकरणविषयकं तु अन्तिमं वाक्यद्वयं भवति काचित् भिन्ना शैली तत्र आश्रिता अस्ति कदाचित् अत्र अस्माभिः चिन्त्यते वैदिकविज्ञानसम्मेलनम् इति मातृकास्वपि एतादृशं चिन्तनमस्ति ताः ताः मातृकाः अस्माभिः बहुत्र गृहेषु दृष्टाः पश्यन्तु एका मातृका केरलदेशे प्रचारे अस्ति इदानीम् अन्यत्रापि तस्याः मातृकायाः प्रसारः अनुवादः सर्वं जातमस्ति मनुष्यालय चन्द्रिका इति अतीव प्रसिद्धः ग्रन्थः सर्वत्र पाठ्यते मनुष्यालय चन्द्रिका इति केरलदेशीयः तदुपरि इंजीनियरिंग कमेंट्री ऑन मनुष्यालय चन्द्रिका इति कमपि ग्रन्थं लिखितवान् कश्चन सिविल इंजीनियर एवमेव प्राचीन मातृकायां तत्र मातृका
बहुत्र नैव उपलभ्यते। यदि वा GOML मध्ये स्यात्, नो चेत् केरलेषु उपलभ्यते, बहुत्र उपलभ्यते। गृहे गृहे एषा मातृका अस्ति केरलेषु। तस्याः मातृकायाः प्रचारदेशः केरलदेशः। केरलदेशे तस्यां मातृकायां तादृशानि चित्राण्यपि दत्तानि सन्ति। अर्थात् प्रतिश्लोकम् एतादृशं गृहं निर्मय, यथा इदानीम् इंजिनियरिंग् ड्राइंग् क्रियते तादृशं चित्रमपि उपलभ्यते। तदाश्रित्य मनुष्य इंजिनियरिंग कमेंट्री ऑन मनुष्यालय चंद्रिका उपलभ्यते इति मन्ये। प्रसिद्धः ग्रन्थः इदानीं निर्मितः अस्ति। एवमेव बरोडा देशे, पुनः बरोडा देशम् अतएव गच्छामि, बरोडा इंस्टिट्यूट मध्ये लक्षशः मातृकाः सन्ति। यथा वर्णलेपः, वर्णलेपः, विचित्रोत्पत्तिः, अर्थात् इदानीं अस्माभिः कलर निर्मेयम् अस्ति। यदि कॉटन अस्ति, कॉटन व्हाइट कॉटन भवति, तद् मूलतः वर्णयुक्तं भवेत्, वर्णरञ्जितं भवेत्। तस्य निर्माणं कथं? तत्र काचित् मातृका अस्ति, केन संयोगेन तत्र कॉटन तस्य मूलतः एव तादृश वर्णरञ्जितं कॉटन उत्पद्यते। तत्र काचित् एका तादृशी एका मातृका अस्ति। तत्र ब्रिटिश् जनः कश्चित् आगत्य, यदा अहं गतवान्, ब्रिटिश् जनः कश्चित् इंग्लैंड देशतः आगतः, काचित् मातृका एतादृशी अस्ति, तदहं द्रष्टुम् इच्छामि। अर्थात् अस्माभिः ज्ञानं विज्ञानम् इति यदुच्यते, तस्य प्राचीनैः एकेन शब्देन, कदाचित् एकेन श्लोकेन वा तस्य आविष्कारः कृतः। किन्तु अस्माभिः किं चिन्तितमस्ति, कदाचित् अस्य ज्ञानम् अस्माकं नास्ति, अथवा तस्य गांभीर्यम् अस्माभिः न स्मर्यते इति कारणेन तज्ज्ञानं मातृकायां निहितं भवति। तस्य आविष्कारः कदाचित्, तस्य प्रकटनम् अस्माभिः बहुधा चिन्तनेन करणीयमस्ति। इदं काव्ये अपि भवितुमर्हति। पुनः अस्माभिः एतदपि चिन्तनीयमस्ति, एषा परम्परा न केनचित् पुरुषेण अथवा कयाचित् व्यक्त्या एषा परंपरा न निर्मिता अस्ति। अस्माभिः एतस्याः परंपरायाः मूलपुरुषः साक्षात् ब्रह्मा इत्येव चिन्त्यते। एतेषां शब्दराशीनां मूलं तु स्वयं ब्रह्म अस्ति। अतएव अस्माभिः ह्यः अपि चिन्तने तदुक्तमस्ति, य एव वैदिकाः शब्दाः तैव लोके सन्ति, तेषां प्रायशः ते एव अर्थाः सन्ति। यदि वैदिकः शब्दः न स्यात्, लोके शब्दव्यवहारः एव न प्रचलेत्। अतः तेषां शब्दानां मूलं तु वेदः एव अस्ति। वेदात् सर्वम् इदम् एतादृशं यदस्ति, मातृका चिन्तनम् अस्ति, मातृकासु तस्य अक्षरसंग्रहस्य आविर्भावः अस्ति, तस्य तथा परिग्रहणं भवेत्। किन्तु अस्माभिः किं चिन्त्यते, इदानीं लौकिकं सर्वं प्रिंटिंग अस्ति अथवा डिजिटल कॉपी अस्ति इति कारणेन तस्य कदाचित् दूरीकरणम् अस्माभिः क्रियते, बहुत्र जातमपि। अथवा वयं माइक्रोफिल्मिंग कुर्मः, माइक्रोफिल्मिंग मध्ये तस्य मातृका ग्रन्थस्य संरक्षणं विहितमस्ति। इदानीं मूलस्य किमर्थं संरक्षणं कदाचित् चिन्त्यते, बहुत्र एवं जातं। भवन्तः GOML गच्छन्तु, इदानीं तु स्थितिः तत्र समीचीना अस्ति। गवर्नमेंट ओरिएंटल मैन्युस्क्रिप्ट लाइब्रेरी चेन्नई, तत्र एकस्मिन् काले मातृकाणां तथा गतिः आसीत्, कदाचित् रोदनमेव स्यात्। इदानीं तु तैः तत्र कदाचित् संरक्षणं किञ्चित् समीचीनं कृतमस्ति। अन्यत्र एशियाटिक सोसाइटी कलकत्ता गच्छन्तु, भवद्भिः कापि मातृका प्राप्तुं न शक्यते। हजरत बल इति एकं महम्मदीयानां कश्चन संग्रहविशेषः अस्ति, कश्मीरे अस्ति, हजरत बल मध्ये अस्ति। तत्र 80,000 मातृकाः सन्ति, 80,000 मातृकाः। असकृते कदाचित् अहं स्वयं गतः, तत्र अहं दृष्टवान्, याः मातृकाः सन्ति इदानीमपि ताः मातृकाः बद्धाः सन्ति। कासाञ्चन मातृकाणां माइक्रोफिल्मिंग जातमस्ति, माइक्रोफिल्मिंग IGNCA मध्ये अस्ति, किन्तु तासां मातृकाणाम् अभिज्ञानम् इतोपि करणीयमस्ति। नेशनल म्यूजियम इति अस्ति, तत्र एका मातृका अस्ति, पश्यन्तु, एका एव मातृका अस्ति, तत् नेशनल एसेट् इति तैः क्लासिफैड् कृतमस्ति। यदा 1948 मध्ये हस्तान्तरणं जातं जम्मू काश्मीर इत्यस्य,
तदा राज्ञः सन्धौ तदपि आसीत् एका मातृका अस्ति। सा मातृका नाट्यशास्त्रस्य मातृका अस्ति, शारदालिपि लिखिता एका एव मातृका अस्ति। अहं पृष्टवान् एषा मातृका का इति। तत्रत्यः निदेशकः उक्तवान् दिस् इस् द नेशनल एसेट् इति माम् उक्तवान्। एतत् दातुं न शक्यते, द्रष्टुं न शक्यते इति उक्तवान्। अर्थात् तादृश्यः अत्यन्तं पुरातन्यः मातृकाः इतस्ततः इतोपि सन्ति यासां कैटलॉगिंग न जातम्। अस्माकं देशीयाः ऐताळिति नाम्ना प्रसिद्धाः, तेषां तत्र दिल्लीतः MLBD तः ग्रन्थः अपि प्रकाशितः। ऐताळ नामधेयाः भवन्ति, ऐताळ इति आहिताग्नयः भवन्ति, ऐताळ इति आहिताग्नयः भवन्ति। ते रशिया देशे आसन्। तैः उक्तं लेनिन्ग्राड् मध्ये भारतसङ्ग्रहालयः अस्ति। लेनिन्ग्राड् मध्ये भारतसङ्ग्रहालये वेदसम्बद्धाः 5,000 मातृकाः सन्ति। 5,000 मातृकाः। तैः एतदुक्तं, तद् यद् मया श्रुतं तदहं तत्र पुनः स्मरामि। मैक्स् मुलर् महाशयः भारतं नागतः, तत्रैव उपविश्य सः ऋग्वेदस्य सम्पादनं, सायणभाष्य सम्पादनं सर्वं कृतवान्। आधारः कः? आधारः अस्ति तत्र इंडिया ऑफिस लाइब्रेरी मध्ये विद्यमानाः ऋग्वेदमातृकाः। इदानीम् अत्र ये ऋग्वेदपाठिनः सन्ति इदं चिन्तयन्तु, भारते यतः एतद् इदानीम् अहं मम भाषणं पूरयामि, एतद् अस्माकं चैलेंज अस्ति। अत्र अस्माकम् आचार्याः सन्ति रामसुब्रह्मण्यं महाशयाः। अस्माभिः एतत् चैलेंज अस्ति, अस्माकं कृते एतत् चैलेंज अस्ति। पश्यन्तु 1878 पर्यन्तम् अत्र बहवः ऋग्वेदपाठिनः आसन्। बहवः ऋग्वेद किं सहस्राधिकाः, बहवः इति सहस्राधिकाः ऋग्वेदपाठिनः आसन्। सर्वेपि ऋग्वेदपाठिनः तादृशाः येषां मुखे ऋग्वेदः विलसति स्म। 10,000 ऋचः मंत्र ते सर्वे ऋग्वेदपाठिनः। तदानीम् एकः अपि ऋग्वेदग्रन्थः अर्थात् ऋग्वेदवाङ्मयम् एकमपि न मुद्रितमासीत्। ऋग्वेदमुद्रणं तु 1878 ततः आरभ्य एव अस्ति। ततः परम् अस्माभिः किं कृतमस्ति पश्यन्तु, मैक्स् मुलर् द्वारा यद् वाङ्मयं प्रकाशितं ऋग्वेदस्य, प्रायशः तस्यैव वाङ्मयस्य प्रतिध्वनिः सर्वत्र अस्ति। ऋग्वेद ग्रन्थाः ये उपलभ्यन्ते अधुना 99.99 स एव ग्रन्थः तस्यैव प्रतिध्वनिः अस्ति। अर्थात् भेदः कर्तुं न शक्यते तदहं जानामि, किन्तु किं तत्र प्राचीना अस्माकं का वा पद्धतिः आसीत्, कुत्रापि उल्लेखः नास्ति। उदाहरणं तैत्तिरीय शाखायाम् आन्ध्रीयाणां पाठः संहितायां चतुर्थ युञ्जानः इत्येव प्रवर्तते। एवं कदाचित् प्रदेशभेदः स्यात्। तथैव माध्यन्दिनशाखीयानामपि काशी पाठं ये अनुवर्तन्ते, महाराष्ट्रपाठं ये अनुवर्तन्ते, तेषाम् आदिक्रमे भेदः स्यात्। एवमेव ऋग्वेदस्य पाठक्रमः तत्र उल्लिखितः नास्ति, अस्माकं ग्रन्थेषु कुत्रापि उल्लेखः नास्ति। उल्लेखः करणीयः अस्ति, परम्परानुरूपम् अस्माभिः सा उल्लेखः करणीयः अस्ति। किन्तु अस्माभिः यथा सतारातः मुद्रिते ऋग्वेदग्रन्थे ऋग्वेदवाङ्मये इति चिन्तयामः, अथवा पूणातः मुद्रिते ऋग्वेदवाङ्मये इति चिन्तयामः। प्राचीनपद्धतिः तत्र उल्लिखिता नास्ति। पदपाठः कथम्, एवं पदपाठस्य का व्यवस्था अस्ति, एतत् सर्वं तत्र उल्लिखितमस्ति। पुनः अस्मिन् काले तु एतत् सर्वं पुनः विचारणीयमस्ति। के गोत्रीयाः तेषां को वा वेदः स्वशाखारूपः, तत्र अस्माकम् उल्लेखः नास्ति। किन्तु परम्परानुरूपं शाण्डिल्यशाखीयः किं सामवेदीयो वा अथवा भरद्वाजगोत्रीयः किम् अथर्ववेदीयो वा, एतत् सर्वम् अस्माभिः अनुगन्तव्यमस्ति।
यदि परंपरा रक्षणं नाम पुनः अस्माभिः एतत् सर्वम् आकलनीयं। यदि वयं पुनः मातृकाः प्रति यदि गच्छामः, मातृकासु किम् इदम् उपलभ्यते वा, अस्माभिः एतत् पुनः अनुसन्धेयमस्ति। नो चेत् दक्षिणदेशे बहवः तैत्तिरीयाः सञ्जाताः, उत्तरदेशे बहवः माध्यन्दिनीयाः सञ्जाताः। किन्तु अथर्ववेदीय मूलं येषाम् अथर्ववेदः, मूलं येषां सामवेदः, तत्रापि या शाखा एतस्य अनुगमनं कुत्रापि नास्ति। कश्चित् छात्रः आगच्छति, वयं तत्र प्रवेशं दद्मः, सः पठति, मतलब तस्य अध्ययनं चलति। किमिदं परम्परानुरूपम् अथवा परम्परा मातृकासु किं लिखितमस्ति प्राचीनकाले, एतस्य अस्माकं पार्श्वे रेकार्ड् नास्ति। अहं किमर्थं कथयामि, रेकार्ड् नास्ति इत्यत्र मम तात्पर्यम्। रेकार्ड् नास्ति इति वयं किमर्थं कथयामः, अस्माभिः कापि मातृका न दृष्टा। मातृकालयं वयं गच्छामः, तत्र पृच्छामः किं गोत्रसङ्ग्रहस्य वेदशाखायाश्च सम्बद्धा काचित् मातृका अस्ति वा, एतत् गोत्रीयः एतत् शाखानुयायी भवति, एवमस्ति वा। यः गृहे परम्परानुरूपं गोत्रपाठं करोति, गोत्रानुसन्धानं करोति, तत्र तु अस्ति, एषा ऋषिः अस्ति, एषा शाखा अस्ति, एतत् सूत्रमस्ति, एतत् सर्वमस्ति। किन्तु तादृशाः बहवः सन्ति, तादृशाः ग्रामाः बहवः सन्ति, येषां ग्रामे बहवः तादृशाः सन्ति शाखाध्यायिनः, तत्रैव परस्तात् गृहे अन्यः अपि अस्ति, किन्तु तस्य न गोत्रं न शाखा न ज्ञायते केन। यावत् पर्यन्तम् अस्माभिः प्रति ग्रामम् अथवा प्रति तहसील इति उच्यते, प्रति डिस्ट्रिक्ट तस्य रेकार्ड न स्थाप्यते, रेकार्ड न क्रियते, कदाचित् कालान्तरे अस्माकं पुरतः महती आपत्तिः सम्भाव्यते। यतः अस्माकं रेकार्ड नास्ति, यस्य देशस्य, यस्य जनस्य, यस्य समूहस्य इतिहासः न ज्ञायते, तर्हि सः आत्मानं गतं मनुते। अगर हम लोग ये सोचें कि हमारे गोत्र क्या था, हमारे जो इस वेद पढ़ने वाले का क्या गोत्र था, वो वेद पढ़ने वाले का क्या गोत्र था पहले 100 साल पहले, 200 साल पहले, 300 साल पहले, ये हमको देखना है। एतद् अस्माभिः अनुसन्धेयमस्ति। एतद् अनुसन्धानपूर्वकं वयं यदि एतत् अनुबन्धि मातृकाः अपि यदि पश्यामः, पाण्डुलिपिं पश्यामः, हस्तलेखं पश्यामः, तर्हि अस्माकं प्रवृत्तौ विश्वासः भवति। एतद् अस्माभिः करणीयमस्ति, मोस्ट एसेन्शियल् टास्क् अस्ति। प्रति ग्रामम् एतत् करणीयमस्ति। अस्मिन् ग्रामे अग्रहारः अस्ति, अग्रहारे ये निवसन्ति तेषाम् इदं गोत्रमस्ति, एषा शाखा अस्ति। अग्रहारं परितः अन्ये सन्ति, अन्येषां किम् अस्ति, किं गोत्रमस्ति, का शाखा अस्ति, तस्य पूर्वे जनाः के शाखाध्यायिनः आसन्, एतत् सर्वम् अस्माभिः करणीयं। नो चेत् कालान्तरे किं भवति, अरे केचन एव पठन्ति अस्मिन् ग्रामे एषा शाखा आसीत् इति, किं प्रमाणम्, तस्य प्रमाणान्वेषणं शतवर्षानन्तरं कर्तुं न शक्यते। सपदि विद्यमाने काले इदम् अस्माभिः करणीयमस्ति। तत्र ग्रामे काचित् मातृका लब्धा स्यात्। किमर्थम् एतत् कथयामि, पुनः पुनः तत्रैव गच्छति। अहम् एकस्य मातृकायाः अनुसन्धानं करोमि स्म। तत्र एकस्य नाम उल्लिखितमस्ति, श्रीपत्तनवास्तव्येन, पङ्क्तिं पठामि, श्रीपत्तनवास्तव्येन लाम्बाकेन लिखितम् इदं पुस्तकम्। पङ्क्तिः एषा अस्ति, श्रीपत्तनवास्तव्येन लाम्बाकेन लिखितम् इदं पुस्तकम्। ततः परम् अहम् एतद् उभयम् अन्विष्टवान्, किं स्थानं, लाम्बाकः कः इत्यादिकं। श्रीपत्तनम् इति द्वयमस्ति भारते मुख्यतः। एकं तु गुजरात् प्रदेशे पाटन् इति उच्यते, पाटन् इति स्थानं, तस्यापि पूर्वतनं नाम श्रीपत्तनम् इति आसीत्। पुनः श्रीनगर्, कश्मीरदेशे श्रीनगर्, तस्यापि नाम श्रीपत्तनम् इति आसीत् एकस्मिन् काले। पुनः लाम्बाकः इति, लाम्बाकः इति कथं, तस्यापि अन्वेषणम् अहं कृतवान्। राजस्थान प्रदेशस्य मातृकाणां कश्चन इतिहासं लिखितवान्। तत्र डुङ्गर्पुर एकं स्थानमस्ति, डुङ्गर्पुर ग्रामे, डुङ्गर्पुर स्थाने लाम्बाका नामेव एकः ग्रामः आसीत् प्राचीनकाले। लाम्बाका नामेव ग्रामः, तत्रत्याः सर्वेपि लिखन्ति स्म लाम्बा लाम्बा। कश्चन भवन्तः स्मरन्ति, क्रिकेट् जनः आसीत् लाम्बा इति, कश्चन क्रिकेट् क्रीडकः आसीत्, कश्चन आसीत्। ते सर्वे, तस्य पूर्वजाः सर्वेपि काश्मीरकाः, ते ततः
निर्वासिताः भूत्वा राजस्थाने केचन निवसन्ति, तत्र लाम्बाकग्रामः। अर्थात् इतिहासः एवं परावर्तितः। केचन इतस्ततः गतवन्तः, ते तैः सह मातृकाः नीतवन्तः, काश्चन मातृकाः इतस्ततः लब्धाः। अतः श्रीपत्तनवास्तव्येन लाम्बाकेन लिखितं। सा मातृका शारदायां लिखिता, शारदालिप्या लिखिता इति कारणेन अहं तद् निश्चितवान्। श्रीपत्तन नाम श्रीनगरं, लाम्बाकः इति नाम तत्रत्यः कश्चित्। मातृका तु लब्धा BORI मध्ये। अतः मातृका संपदां गतिः अत्यन्तं विशिष्टा भवति, अत्यन्तं परिशीलनं करणीयं। भारत नेपाल देशयोस्तु महान् सम्बन्धः अस्ति, अत्यन्तं रेरेस्ट ऑफ रेर इति, अनुपमाः अन्यादृशाः मातृकाः तत्र सन्ति। विशेषतः टीका मातृकाः सन्ति, तंत्र मातृकाः सन्ति। अस्माभिः यदि परिशीलनं क्रियते सहस्रशः ईदृश्यः अप्रकाशिताः मातृकाः लब्धुं शक्याः। एषः अवसरः मम कृते दत्तः इति अहं कुलपतीनां कृते, भवतां समेषां कृते प्रणामान् विनिवेद्य विरमामि। विस्तरात् प्रणामः, नमस्कारः।